श्रीपञ्चमुखहनुमान् कवचम् अस्य मन्त्रस्य ब्रह्मा ऋषिः गायत्रीछन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्रायफट् इति दिग्बन्धः श्रीगरुड उवाचा अध ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेनाध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपं च नयनैर्युतं बाहुभीर्दसभिर्युक्तं सर्वकामार्दसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्टाकरालवदनं भ्रुकुटिकुटिलेक्षणम् अस्त्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालाज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रातारकाक्यं महासुरं जघानशरणं तत्स्यात्सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पासमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विस्पतोमुखम् पञ्चास्यमच्युतमणिकविचित्रवर्णवक्त्रं शशङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्गाक्षमात्यमनिशं मनसा स्मरामि महोत्साहं सर्वशत्रुहरं परम् शत्रुं संहर मां रक्षा श्रीमन्नापदमुद्धरा हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमदनाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवसत्कराय स्वाहा ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य श्रीरामचन्द्रऋषिः अनुष्टुप्छन्दः पञ्चमुखवीरहनुमान् देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकं श्रीरामदूतहनुमत्प्रसादसिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसेत् अध करन्यासः ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः ॐ रुद्रमूर्तये तज्जनीभ्यां नमः ॐ वायुपुत्राय मध्यमाभ्यां नमः ॐ अग्निगर्भाय अनामिकाभ्यां नमः ॐ रामदूताय कनिष्ठिकाभ्यां नमः ॐ पञ्चमुखहनुमते करतलकरपृष्ठाभ्यां नमः अध अङ्गन्या सहा ॐ अञ्जनीसुताय हृदयाय नमः ॐ रुद्रमूर्तये शिरसे स्वाहा ॐ वायुपुत्राय सिकायै षट् ॐ अग्निगर्भाय कवचाय हुं ॐ रामदूताय नेत्रत्रयाय औषट् ॐ पञ्चमुखहनुमते स्त्राय फक् पञ्चमुखहनुमते स्वाहा इति दिग्बन्धहा अथ ध्यानं वं देवानरनारसिंहकगराट् प्रौढास्वक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं दे दीप्यमानं हस्ताब्जैरसिकेटपुस्तकसुधाकुम्भां कुसत्रिंहलं कट्वाङ्गं फणिभूरुहम् दशभुजं सर्वारिवीरापहम् अथ मन्त्रः ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःकनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय सा पिङ्गलनयनाय अमितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गलक्ष्मणमहाकपिसैन्यप्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुणसखाय सीता सहित सीतासहितरामवरप्रदाय षट्प्रयोगागमपञ्चमुखवीरहनुमन्मन्त्रजपे विनियोगः ॐ हरिमर्कटमर्कटाय भं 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 औषट् स्वाहा ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा ॐ हरिमर्क कटमर्कटाय खें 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 मारणाय स्वाहा ॐ हरिमर्कटाय ॐ हरिमर्कटमर्कटाय लुं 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 आकर्षितसकलसम्पत्कराय स्वाहा ॐ हरिमर्कटमर्कटाय धं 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 शत्रुस्तम्भनाय स्वाहा ॐ टं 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 कूर्मामूर्तये पञ्चमुखवीरहनुमते परयन्त्रपरतन्त्रोच्चाटनाय स्वाहा ॐ कं खं गं घं ञं झं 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 टं ठं डं ढं नं तं धं दं धं नं फं फं वंफं मं यं रं लं वं सं शं सं लं क्षं स्वाहा इति दिग्बन्धः ॐ पूर्वकपिमुखाय पञ्चमुखहनुमते टं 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 सकलशत्रुसंहारणाय स्वाहा ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रीं ह्रीं ह्रूं ह्रैं ह्रौं ह्रहा सकलभूतप्रेतदमनाय स्वाहा ॐ पश्चिममुखाय गरुडाननाय पञ्चमुखहनुमते मम् मं मम मं मम मं मं सकलविषहराय स्वाहा ॐ उत्तरमुखाय आदिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुखहनुमते स्वाहा ॐर्ध्वमुकाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्य ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीर हनुमते स्वाहा भूतप्रेतपिशाच परयन्त्र परतन्त्रोच्छटनाय स्वाहा सकलप्रयोजननिर्वाहकाय हनुमते श्रीरामचन्द्र वरप्रसादाय जं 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 स्वाहा इदं कवचं पठित्वा तु महाकवचं पटे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पटे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पटे नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पटे नित्यमिष्टकामार्थसिद्धिदं नववारं पटे नित्यं राजभोगमवाप्नुयात् दशवारं पटे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेध्रुवम् निर्पलोरोगयुक्तश्च महाव्याद्यादिपीडितः कवचस्मरणेन वा महाबलमवाप्नुयात् इति सुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्